श्रीगुरुभ्यो नमः तत्सत् ॐ गणानां त्वा गणपतिगं हवामहे कविं कविनामुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पथ आनः श्रृन्नोतिभिः सीदसादनम् श्रीमहागणपतये नमः एकदन्तं महाकायं लम्बोदरङ्गजाननं विघ्नविनाशकं देवं हिरम्भं प्रणमम्यहम् ओं श्रीगुरवे नमः गुरुदेवाय विद्महे श्रीचैतन्यरूपाय धीमहि तन्नो प्रचोदयात् ॐ गुरुर्ब्रह्मा गुरुर्विष्णुगुरुर्देवमहेश्वरः गुरुरेव परं ब्रह्म तस्मै श्रीगुरवे नमः सर्वमङ्गलमङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणि नमोस्तुते सृष्टिस्थितिविनाशानां शक्तिभूते सनातनि गुणाश्रये गुणमये नारायणि नमोस्तु ते शरनागतदीनार्तपरित्राणपरायणे सर्वस्यार्ति हरे देवि नारायणी नमुस्तु ते जयन्ती शिवाक्षमा का दुर्गाशीवाक्षमाधातृ स्वाहा स्वधनमुस्तु ते महिषघ्नि महामाये चामुण्डे मुण्डमालिनि आयुरारोग्य विजय देवी नमुस्त काली काली महाकाली कालि के पापारिणी धर्म काम प्रदे देवी नारायणी नमुस्त अथ शुद्ध शक्ति खड़गमाला ओ अस्य श्री भुवनेश्वरी खड़गमाला मंत्रस्य श्री प्रकाशात्मे गायत्री श्री भुवनेश्वरी छंदुवनेशरीदेवता हंग रंकी लकं श्री भुवनेश्वरी परम्बा प्रसन्नार्थे जपे विनियोगः ओम श्री प्रकाशात्मरिषये नमः गायत्री छंदसे नमः श्री भुवनेश्वरी देवता वै नमः हं वीजाय नमः इं शक्तये नमः कीलकाय नमः श्रीभुवनेश्वरी परम्बाप्रसन्नार्थे जपे विनियोगाय नमः श्रीप्रकाशात्मरिषये नमः गायत्री छन्दसे नमः

स्मरे विलोचनं तं सत्पुस्तकं जप्यवटिं दधाना सिंहासनं मध्यमयन्त्रसंस्थां श्रीतत्त्वविद्यां पराम्बां भजामि य एनं सञ्चिन्तयन्मन्त्री सर्वकामार्थसिद्धिदाम् तस्य हस्ते सदैवास्ति सर्वसिद्धिर्न संशयः तद्रिशं खड्गमाप्नोति येन हस्तस्थितेन वै अष्टादश महाद्वीपे सम्राट भोक्ता भविष्यति ओं श्रीं ह्रीं श्री भुवनेश्वरी हृदय शिरो देवी शिखा देवी कवच देवी, देवी नेत्रदेवी अस्त्रदेवी कराल सरस्वती श्री दुर्गे उषे लक्ष्मी श्रुतिस्मृति स्म्रि, धृतीश्रद्धे मेधेरति का श्री भुवनेश्वरी दिव्यौघ गुरु रूपिनी सिद्धौघ गुरु रूपिनी मानवौघ गुरु रूपिनी श्री गुरु रूपिनी परम गुरु परा परापर गुरु रूपिनी परमेश्ठी गुरु रूपिनी अमृत भैरव सहित श्री भुवनेश्वरी हृदय शक्ति शिरह शक्ति शिखाश कवच शक्ति नेत्र शक्ति अस्त्र शक्ति अस्त्रशक्ति गगन रक्त करुष्मे सर्वानंदमय चक्र स्वामी गायत्री सहित ब्रह्मा मयी सावित्री सहित विष्णुमयी सरस्वती सहित रुद्रमयी लक्ष्मी सहित कुबेरमयी रतिसहित काममयि पुष्टिसहित विघ्नराजमयि शङ्खनिधिसहित वसुधामयि पद्मनिधिसहित वसुमतीमयि गायत्र्यादि सह श्रीभुवनेश्वरी ह्रं हृदयदत्वे ह्रीं शिरो देवि ह्रूं शिखा देवि ह्रीं देवी। ह्रौङ्नेत्रदेविहृ अस्त्र देवि सर्वसिद्धिप्रद चक्रस्वामिनि अनङ्गकुसुमे अनङ्गकुसुमातुरे अनङ्गमदने अनङ्गमदनातुरे भुवनपाले गगन वेगे अनङ्गवेगे अनङ्ग वेगे चक्रस्वामीन करल वि करल उमे सरस्वती श्री दुर्गे उषे लक्ष्मी श्रुति स्मृति धृति श्रद्धे मेधरति कांति आर्य सर्व संशोभन ब्राह्मी माहेश्वरी कौमारी वैष्णवी वाराहि इन्द्राणि चामुण्डे महालक्ष्म्यं नङ्गरूपे नङ्गकुसुमे मदनातुरे भुवनवेगे भुवनपालिके सर्वशिशिरे नङ्ग मदने नङ्गमेखले सर्वाशा परिपूरकचक्र चक्रस्वामिनि इन्द्रमय अग्निमयी यममयि नैरितिमयि वरुणमयि वायुमयि सोममयि शानमयि ब्रह्ममयि अनन्तमयि वज्रमय अग्निमयि दण्डमयि खड्गमयि पाशमयि अङ्कुशमयि गदामयि त्रिशूलमयि पद्ममयि चक्रमयि वरमयङ्कुशमयि पाशमयि अभयमयि वटुकमयि यगिनिमयि क्षेत्रपालमयि गणपतिमयि अष्टवसुमयि द्वादशादित्यमयी एकादश रुद्रमयि सर्वभूतमयि अमृतेश्वरसहित श्रीभुवनेश्वरि त्रैलोक्य मोहन चक् कृष्ण नमस्ते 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 स्वाहा श्रिंगरिंग श्रिंग ओंग फल श्रुति कथा महादेवी भुवनिंग शिंग महेश्वरी कथयामि महादेवी भुवने सिंहमहेश्वरीम् अनायासदृशो विद्या नान्यज्ञानस्य साधने नात्र चित्तविशुद्धिर्वा नारिमित्रदिदूषणं न वा प्रयासबाहुल्यं समायासमयादिकं देवैर्देवत्वभिधये सिद्धैखेचरसिद्धये पन्नगैराक्षसैर्मर्तैर्मुनिभिश्च मुमुक्षुभिः कामिभिर्धर्मिभिश्चार्थलिप्सुभिः सविता परा न तथा व्यायबाहुल्यं कामक्लेशकरं तथा य एवं चिन्तयन्मन्त्रिसर्वकामर्थसिद्धिदं तस्य हस्ते सदैवास्ति सर्वसिद्धिर्न संशयः गद्यपद्या महीवानी सभा यंग विजयी भवेत तस्य दर्शनमात्रेण वादिनो निष्कृतादरः राजानोऽपि हि दासत्वं भजन्ते किं प्रयोजनः दिवारत्रौ कर्तुश्चैव क्षमो भवेत् सर्वस्यैव जनस्येहवल्लभः कीर्तिवर्धनः अन्ते च भजते देवी देविघनत्वं दुर्लभं नरः चंद्र सूर्य सो भूत वसेसिकयुत दिवे न तस्या दुर्लभ किंचितिथ यो वेत्ती श्री भुवनेश्वरी श्रीभुवनेश्वरीहसुद्धशक्तिगमालास्त्रोत्र ओ यदक्षरं परिभ्रष्टं मात्रहीनं च यद्भवेत् पूर्णं भवतु तत्सर्वं तत्प्रसादात् ओ